संस्कृते लघुवाक्यं भवति। समीचीनं समीचीनं बहुदुक्तं समीचीनम्। आङ्ग्लभाषायाः क्रमे विभक्तिः पृथक् निर्दिष्टा, अतः सर्वेषां शब्दानाम् एकमेव रूपं, पुनः विभक्तेः रूपान्तरं नास्ति, तत् समीचीनं। किन्तु आङ्ग्लभाषायां यु इत्युच्यते, यु इत्युक्ते एकवचनं वा बहुवचनं वा? तदानीं किं भवति, अर्थज्ञानाय कश्चन क्लेशो भवति। इदानीम् अध्यापकः अस्ति यु, शिष्यः अस्ति यु, कुत्रापि एवं नास्ति, विशेषो नास्ति। संस्कृते कश्चन विशेषो विद्यते, सा भाषा कर्मणि प्रयुज्यमाना रुचिकरा भवति। कर्मप्रयोगे यथा अहं शालां गतः, भोजनं भुक्तं, चित्रं दृष्टम्, इतोपि लघु कुत्र अस्ति? आङ्ग्लभाषया कथयतु। फलं खादितम्, आङ्ग्लभाषया उच्यतां कति पदानि भवन्ति? फलं, जलं पीतं। परिवर्तनं करोतु आङ्ग्लभाषया, तथा नोच्यते वा? व्यवहारे यथा अस्ति तथा उच्यताम्। मया जलं पीतम् इति वक्तव्यं, स मया इति न कथयति, जलं पीतम्। व्यवहारे तथा अस्ति वा? प्रयोगो नास्ति। एव कर्तरिप्रयोगे वाक्यानि दीर्घानि भवन्ति, कर्मणि प्रयोगे वाक्यं लघु लघु भवति। मठः गतः अथवा मठः दृष्टः, मठो द्रष्टव्यः, पदद्वयेन वाक्यं परिसमाप्तम्। अतएव संस्कृतभाषायाः विशेषः विस्तरेणापि कथयितुं शक्यते लघुवाक्येन। व्यवहारे किमभवत् अस्माकं शब्ददारिद्र्यम् इति वयं वदामः। अत्र किं अस्य किं तस्य किम् इति बुद्धौ न स्मर्येतः, व्यवहारे न प्रयुक्तम्। इदानीं स्विच् इत्यस्य पिञ्चः इति वदन्ति, पूर्वं स्विच् आसीत् वा न वा? अतः अस्माकं तत्र क्लेशः कः? शब्ददारिद्र्यं, लिङ्गनिर्णयः, विभक्तिरूपाणि, एतानि अभ्यासेनैव क्रियन्ते। किन्तु तदेव व्यवहारे नास्ति, व्यवहारपथे संस्कृतं नास्ति इत्यतः किञ्चिदेव क्लेशः न भूयते। वस्तुतः तत्रापि क्लेशो नास्ति। अहं तु पश्यामि, यथा मनः संस्कृते एव चिन्तयति तदानीं सुलभं भवति। कन्नडभाषया चिन्तयित्वा अनन्तरं परिवर्तनं कृत्वा इति कथयति, दोषो भवति। तस्य समीपे वदामि इति कन्नड अस्माकं नाम, तस्य समीपे वदामि इति नास्ति, तं वदामि। तस्य समीपे वदामि, समीपे कथं भवति? समीपे इत्युक्ते अत्र अस्ति, अत्र वक्तव्यं। संस्कृतम् आगच्छति, अहं संस्कृतं जानामि इत्यर्थे मम संस्कृतम् आगच्छति। अनन्तरम् अहं शालां गन्तव्यम् इति वदन्ति, तत्र को दोषः? अहं पाठं पठितव्यं, दोषः अस्ति। कुत्र? सम्यक् करोतु पश्याम्यहम्। अहं पाठः मया तथा वक्तव्यम्, अहं पाठं पठितव्यम् इति वदन्ति। कन्नडभाषया चिन्तयित्वा अनुक्षणं संस्कृतेन परिवर्तयति, दोषो भवति। अतः संस्कृतभाषया चिन्तनं यथा भवति तथा अभ्यसनीयम्। अस्तु, प्रारभामहे। 7 निमेषाधिकाः भवन्ति। ॐ
वंशऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः सद्गुरुभ्यो नमः। स्वामी सच्चिदानंदेंद्र स्वामी विवेकानंदेंद्र सद्गुरुभ्यो नमः। इदानीं बृहदारण्यके मैत्रेयी ब्राह्मणे याज्ञवल्क्यः मैत्रेयीम् उपदिशति। तत्र श्रवणं मननं निधिध्यासनम् इति विचारः प्रस्तुतः। श्रवणे के अंशाः इति ह्यः निरूपिताः। वाक्यार्थः, अनुभवस्वरूपणम्, अध्यारोपापवादः तथा पदवाक्यप्रमाणानि, एतानि अध्यासभागाः, एतानि अंशानि सञ्चिन्त्य वर्तन्ते। अद्य तदेव किञ्चिदनूद्य अग्रे कार्यते। किमस्ति अत्र श्रुतिः एवमस्ति। श्रुतिं पठामि। श्रुतिर्नाम याज्ञवल्क्यस्य मैत्रेय्यै उपदेशः। ब्रह्मतं परादात् यो अन्यत्र ब्रह्मवेद। असबोधबोधः तं ब्रह्म परादात् यो अन्यत्र ब्रह्मवेद। क्षत्रं तं परादात्। परादात् इति शब्दस्य तिरस्कुर्यात् इत्यर्थः। परादात् शब्दस्य कोऽर्थः? तिरस्कुर्यात्। यो अन्यत्र आत्मनः क्षत्रं वेद। लोकास्तं परादुः यो अन्यत्र आत्मनो लोकान् वेद। देवास्तं परादुः यो अन्यत्र आत्मनो देवान् वेद। भूतानि तं परादुः यो अन्यत्र आत्मनो भूतानि वेद। सर्वं तं परादात् यो अन्यत्र आत्मनः सर्वं वेद। इदं ब्रह्म इदं क्षत्रम् इमे लोकाः इमे देवाः इमानि भूतानि इदं सर्वं यदेवात्मा इत्युपदेशः। अयम् आगमोपदेशः। आगमोपदेशो नाम वस्तुतो विद्यमानस्य यथार्थतया केवलम् उपदेशः, युक्तिर्नास्ति। अत्र किञ्चित् वक्तव्यमस्ति। श्लोकम् एकं लिखामि। ज्ञानोत्थम् अनूद्यात्। नित्यात्वत्तम् अशेषतः। इदं ब्रह्मेति वचसा। इदं ब्रह्मेति वचसा सर्वमात्मेति नोन्वदत्। सर्वमात्मेति नो वदत्। श्लोकः वार्तिकश्लोकः। तत्र अज्ञानोत्थमनूद्योतौ पदच्छेदं करोतु। प्रथमचरणं चरणचतुष्टयमस्ति। तत्र अर्धश्लोकः, अत्र पूर्णश्लोकः। अज्ञानोत्थमनूद्योतौ पदच्छेदः कथम्? अतः समीचीनम्। अज्ञानोत्थम् अत्र पदच्छेदः नापेक्षितः। मिथ्याकृतं पदद्वयम्। इदं ब्रह्म इति वचसा। ब्रह्मेति वचसा कसन्धिः? गुणसन्धिः। सर्वम् आत्मेति। अत्रापि आत्मा इति गुणसन्धिः। नो वदत्, नः वदत्, पूर्वरूपसन्धिः। एवं
अज्ञानोत्थम इति प्रथमपदेन किं करोति? अज्ञानं नाम अध्यासः, अविद्या। अविद्यया उत्थम उत्थम नाम कल्पितम् इत्यर्थः। अज्ञानोत्थम इत्यस्य विग्रहवाक्यं कथं? विग्रहवाक्यं समासस्य अज्ञानेन उत्थम तृतीयसमासः। अज्ञानेन उत्थम अज्ञानोत्थम। यद्यपि अज्ञानेन इति करणे तृतीया वा निमित्ते तृतीया वा इति चर्चान्या, किन्तु अज्ञानेन उत्थमित्यं तु समासः। अत्र अविद्यया अज्ञानशब्दस्तु अविद्यार्थकः, अविद्याध्यासः, तत्र भेदो नास्ति। अविद्यया उत्थं कल्पितं। किं कल्पितम् इति वदति? अनूद्यतः मिथ्यात्वम् अशेषतः। अशेषतः अनूद्य, अशेषतः अनूद्य इत्यत्र अज्ञानेन कल्पितो राशिः वर्तते। अविद्या कल्पितः राशिः। राशिः कथम् इत्युक्ते इदं जगत्, अस्य जगतः अव्याकृतरूपम्। अतः व्याकृतं नाम व्याकृतं जगत्, अव्याकृतं जगत्। एतावदेव अज्ञानोत्थम्। अज्ञानेन दृष्टं किम् इत्युक्ते प्रथमं तावत् व्याकृतं जगत्। व्याकृतं जगत् इति विस्तरेण कथनीयं। यथा अयं प्रपञ्चः, देशः, कालः, पदार्थाः, जनाः, देवः, अस्मिन् जागृतप्रपञ्चे यद्यद् गृह्यते, दृश्यते, श्रूयते, मनसा कल्प्यते, सर्वमपि व्याकृतं जगत्। अत एव व्याकृतं जगत् इत्यस्य विवरणं भाष्यकारः नामरूपात्मकं जगत् अनेककर्तृभोक्तृसंयुक्तस्य प्रतिनियतदेशकालनिमित्त क्रियाफलाश्रयस्य इत्यादि विस्तरेण उक्तवान्। अस्य जगतो नामरूपाभ्यां व्याकृतस्य कुत्र जन्माद्यसः इति सूत्रं समीचीनं। तद्व्याकृतं जगत्, तद्व्याकृतं जगत् यदा प्रलयकाले वा सुषुप्तिकाले वा मरणकाले वा अव्याकृतं तिष्ठति, बीजात्मना अवतिष्ठते इति ऊह्यते। यद्यपि सुषुप्तो प्रपञ्चः नानुभूयते, तथापि तत्र अवस्थितिः कल्प्यते। एवं कल्पितम् उभयमपि, अयं प्रपञ्चोऽपि कल्पितः, प्रपञ्चस्य अव्याकृतस्वरूपमपि कल्पितः। उभयमपि कल्पितं कुतः इत्युक्ते अध्यासेन। अस्माकं स्वरूपमिथ्याज्ञानेन, अस्माकम् आत्मानात्मनोरितरेतराध्यासेन अहम् इदमस्मि इति स्थित्वा इदं पश्यामि जगत्। अत्र अहं बुद्धिर्न भवति, जगन्नैव दृश्यते। जगत् वर्तते वा न वा इति प्रश्नः अन्यः। वयं न पश्यामः जगत्, तदानीमपि जगत् वर्तते वा न वा इति चर्चा अन्या। सा चर्चा अत्र न क्रियते। केवलं इदानीं बहु अहं न पश्यामि, तावता नास्ति इति अङ्गीकर्तुं शक्यते वा? तथापि वेदान्तेषु यत् प्रमाणगोचरं न भवति तस्य अस्तित्वे अभ्युपगमो नास्ति। वेदान्ते प्रमाणेन लक्षितं किल वस्तु अस्ति इति अभ्युपगम्यते, लक्षणप्रमाणाभ्यां वस्तुसिद्धिः। अत एव अत्र यानि प्रमाणानि सर्वाणि प्रविष्टानि इति कृत्वा व्याकृतं जगत् अनूद्य, अत्र पश्यतु, अनूद्य इति पदमस्ति। अनूद्य इत्युक्ते भवता पूर्वमेव ज्ञातं, पुनः श्रुतिः अनुवदति। इदानीं भवता किमपि ज्ञातं, तद् ज्ञात्वा तदनूद्य अन्यत् किञ्चित् अधिकं वदामि, तदानीं भवतः वाक्यं यदि अहं कथयामि तद् अनुवादः। अनुवादः विधेयः इति भागद्वयं वाक्यम्। अनुवादो नाम पूर्वमेव ज्ञातो विषयः, विधेयो नाम अपूर्वतया ज्ञापनविषयः। सः वृक्षः इति वदामि, चम्पकवृक्षः,
सवृक्षः चम्पकवृक्षः तत्र सवृक्षः इति भवतामपि चक्षुषा गृह्यते चम्पक इति न जानन्ति इति कृत्वा किल मया पुनः उच्यते एवं एषः इति अनुवादभागः कार्तिकः तस्य नाम न ज्ञातवान् कार्तिकः सर्वत्र वाक्ये भागद्वयम् एको भागः ज्ञातः अपूर्वः अन्यो भागः अज्ञातः अज्ञातभागे एव वाक्यस्य तात्पर्यम् अतः अज्ञानोर्थम् अनूद्य इत्यस्य अस्माकं शास्त्ररीत्या अध्यारोप्य अज्ञानेन कल्पितमपि तथा वर्तते इति कृत्वा तथा नास्ति इति अनन्तरं कथयति किल अतः अनुवादः योऽयं सर्पः सा रज्जुः योऽयं सर्पः इति अज्ञानिदृष्ट्या दृष्टं सः रज्जुः इति विधेयभागः योऽयं स्तम्भः पुमानेशः योऽयं स्तम्भः पुमान् अथवा योऽयं पुमान् स्तम्भः यथा कथञ्चित् अज्ञानांशः अनूद्यते विशेषांशः बोध्यते बोधनांशः शास्त्रेण इष्टः भवता ज्ञातः अज्ञातवंशः अत एव कथयति भगवान् अत्र अज्ञानोत्थम् अनूद्य मिथ्याकृतम् अशेषतः मिथ्याकृतं नाम मिथ्याज्ञानेन कल्पितं कल्पितम् अर्थं यतोहि तृप्तविधातुः कः धातुः क्लुपु सामर्थ्ये को धातुः धातुपाठः भवति न क्लुपु सामर्थ्ये इति धातुः ऊदितानां वेट् व्याकरण वेट् सेट् इति जानन्ति वा वेट् सेट् अनिट् वेट् यत्र वेट् भवति क्लुप्तं कल्पितम् उभयमपि रूपं भवति वेट् अतः कल्पितं मिथ्या कल्पितम् अशेषतः शास्त्रं किं करोति ब्रह्मणि यद्यद् मिथ्या कल्पितं सर्वमपि राशिं कृत्वा व्याकृतं जगत् अव्याकृतं जगत् एतावदेव किल ब्रह्मणि कल्पितं द्वयमेव इदं व्याकृतं जगत् अस्य बीजरूपेण अवस्थितम् अव्याकृतं जगत् एतद्द्वयमपि भवतां मिथ्याज्ञानेन कल्पितम् एतद् वार्तिकारः इदानीं कथयति इदानीम् अन्ततो किं कथयति इदं सर्वं व्याकृतम् अव्याकृतं च ब्रह्म इदं ब्रह्म इदं क्षत्रम् इदं सर्वं यदयमात्मा इत्यादि अर्थतः सर्वमात्मा भवत्स्वरूपमेव भवान् अन्यथा पश्यति यथा भवान् स्वप्ने एक एव सन् प्रपञ्चमपि पश्यति जनान् पश्यति सर्वे जनाः सर्वोऽयं प्रपञ्चः स्वप्ने मम स्वरूपमेव यतोहि मम मने एव तथा रूपं भजति स्वप्नस्य रूपं किं मम मनः मम मनश्च अहमेव तर्हि स्वप्नप्रपञ्चो अहमेव यथा तथा जाग्रत्प्रपञ्चोऽपि भवानेव अत्र आत्मनोऽन्यत् किमपि नास्ति इत्युपदेशः अत्र आत्मनोऽन्यत् किमपि नास्ति इति नूतनः उपदेशः बोधः पूर्वं सर्वं मत्तोऽन्यत् इदमन्यत् इदानीम् अन्यबुद्ध्या भेदबुद्धिः ज्ञाप्यते भेदबुद्ध्या किं भवति उभयोरपि दुःखं यः पश्यति यो दृष्टः इदानीं कश्चन आगच्छति तं भेदबुद्ध्या यदि भवान् पश्यति तस्यापि दुःखम् अस्यापि दुःखम् अस्य क्लेशः तस्य तदानीमेव दुःखं भेदबुद्धिर्नाम पृथक्तया पश्यति त्वम् अहम् इति पश्यति सः एषः इति पश्यति अनन्तरम् उच्चनीचभावेन पश्यति अनन्तरम् अन्येपि भवन्ति वर्णाश्रमवयोवस्थ विशेषाध्यासमाश्रित्य कुत्र अध्यासमस्ति एवं विशेषाध्यासः बहवो भवन्ति अहं छात्रोऽस्मि सः छात्रः न सर्वत्रापि अस्माकं दोषः भेदबुद्ध्याश्रितः यदा यदा भेदबुद्धिर्भवति तदानीम् अस्माकं रागद्वेषः कोपः भयं पक्षपातः ततः मात्सर्यं सर्वे दोषाः भवन्ति
भेदबुद्धिमाश्रित्य। अतः अत्र कथयति इदं सर्वम् आत्मैव भवतः एव स्वरूपं किमर्थं तथा भवान् करोति तत्र विवरणम् एतेषां पश्यामः। बहु सम्यक् अस्ति वार्तिकस्य विवरणं श्लोकं पठामि इतः परं न लिखामि। आत्मधीमात्रगम्यार्थात् यतस्तदन्योऽवभासते तद्दर्शननिषेधार्थं ब्रह्मेत्याह पराश्रुतिः। ब्रह्म आत्मा इति ज्ञाते अनुभवेन ज्ञायते, तद्ब्रह्म इति ज्ञाते परोक्षेण ज्ञायते। यथा देवलोककथा इन्द्रो वर्तते वा न संशयः। यमः नचिकेतसं पृष्टवान्, यमः अस्ति इति किं प्रमाणं किमपि नास्ति। अतः पारोक्षे वस्तूनि उच्यमाने अस्माकं बुद्धौ श्रद्धामात्रं प्रमाणम्, अनुभवः न भवति। अतः अत्र श्रुतिः किं करोति तद् ब्रह्म मया उच्यमानम् आत्मा, आत्मा नाम अनुभवस्वरूपः। तदानीं किं भवति पूर्वं किमासीत् ब्रह्म पारोक्षतया निर्दिष्टम् आत्मधीमात्रगम्यार्थात् आत्मबुद्ध्या ब्रह्म ज्ञातव्यं। यतः तदन्यो भासते आत्मनो अन्यदपि अवभासते। अहम् एतावदेव परिचितमस्मि मत्तोऽन्यदिदं सर्वमस्ति इति भावना अस्माकं बुद्धौ आजन्मनः दृढतरा अस्ति। अतः या भेदबुद्धिः या अन्यत्वबुद्धिः सैव अनर्थहेतुः इति कृत्वा तन्निवारयितुम् इदानीम् अज्ञानेन कल्पितं राशिं कृत्वा तं राशिं निराकरोति। वस्तुतः आत्मा विज्ञापनीयः न। आत्मा मामहं जानाम्येव, मद्विषये मम अज्ञानं वा संशयज्ञानं वा कदापि नास्ति। सर्वदा अहं सम्यक् जानामि इत्येव चिन्तयामि। अहं सम्यक् जानामि, तम् अहं न जानामि, अन्यं न जानामि। मां तु यथावस्थितं जानामि इत्येव निश्चिन्वन्ति, किन्तु तद् ज्ञानं यथा ज्ञानं न भवति। देहेन्द्रादिषु अभ्यस्य किल ज्ञानं वर्तते। इदानीं तद्दर्शननिधे निषेधार्थं तथा दर्शनम् आकाशे जगति सर्वात्मभावः अपेक्षितः। सर्वमात्मा इदं सर्वं यदयमात्मा इति तथा दृष्टिश्चेत् भवतोऽपि आनन्दः, जगतोऽपि आनन्दः, जनानामपि आनन्दः, रागद्वेषो न भवतः। सर्वे दोषाः अपगच्छन्ति, सर्वाणि फलानि आप्तानि भवन्ति इति कृत्वा इदं सम्यक् दर्शनम् एवमुच्यते। इदं ब्रह्म इदं क्षत्रम् इमे लोका इमे देवा इमानि भूतानि इदं सर्वं यदयमात्मा। एतावत्पर्यन्तम् इदं सर्वं पर्यन्तम् अनुवादभागः यदयमात्मा इति विधेयः। इदानीं उच्यते विवरणम्। कार्यात्मा कारणात्मा च द्वौ आत्मानौ परात्मनः प्रत्यग्याथात्म्यमोहोत्थौ तन्नाशे दृश्यते स्वयं नश्यतस्ततः। अत्र कार्यात्मा कारणात्मा। कार्यात्मा नाम व्याकृतं जगत्, केवलं व्याकृतं जगदित्येव न भवति। व्याकृतजगतः आस्पदं आस्पदं ब्रह्म व्याकृतं जगत्, ब्रह्मैव व्याकृतजगद्रूपेण अवभासते। तदानीं किं भवति मिथ्याज्ञानं जगद्रूपं तदास्पदं भूतं ब्रह्म। इदानीं ते वदन्ति इदं मिथ्या इदं जगदिति वदामः किल, इदं शब्दगोचरं तु आस्पदं, जगत्शब्दस्तु कल्पितं। कल्पिते प्रदेशे इदन्तापि कल्पिता इदमिति वदन्ति किल। इदा यथा शुक्तिकायां रजतं पश्यामः, इदं रजतमिति रजतबुद्धिरपि कल्पिता, तत्र इदम् इति शब्दोपि रजतास्पदत्वेन तदपि कल्पितम्। अतः वदन्ति कार्यात्मा, कार्यात्मा नाम व्याकृतं जगत्, कारणात्मा नाम अव्याकृतं जगत्, उभयमपि कल्पितमेव। द्वावात्मानो, द्वावात्मानो नाम केवलं ब्रह्मणः इदं कारणस्वरूपम् इदं कार्यस्वरूपम् इति वदन्ति किल, वस्तुतो तथा नास्ति। कार्यं कारणं द्वौ न भवतः, एक एव आत्मा। तथा
दृश्यते तस्य निमित्तं किमिति वदन्ति प्रत्यग्याथात्म्यमोहार्थः प्रत्यग्याथात्म्यम् अस्माकं स्वरूपे स्थितः किल स्वरूपेण चैतन्यं तस्मिन् मिथ्याज्ञानं वर्तते तत्र मिथ्याज्ञानेन अध्यासो नाम अभिमानो जातः अभिमानेन एवं जगत् दृश्यते आत्मैव जगद्रूपेण अवभासते अतः प्रत्यग्याथात्म्यमोहोत्थौ एतो कार्यात्मा मिथ्याज्ञानेन दृश्यते कारणात्मा मिथ्याज्ञानेन दृश्यते तन्नाशे मिथ्याज्ञाननाशे उभावपि नश्यते कार्यात्मा कारणात्मा अतएव श्रुतिः अन्यत्र तदेतद् ब्रह्म अपूर्वम् अनपरम् अनन्तरम् अबाह्यम् अयमात्मा ब्रह्म सर्वानुभूः इति वदति याज्ञवल्क्यस्य अन्तिमं वाक्यमिदमेव नित्यनुशासनं तदेतद् ब्रह्म अपूर्वमनपरमनन्तरमबाह्यमयमात्मा ब्रह्म सर्वानुभूः इति वाक्यं संग्रहेण उक्तं ब्रह्म अपूर्वं पूर्वं नाम कारणमित्यर्थः ब्रह्मणो कारणं किमपि नास्ति अनपरं ब्रह्मणः कार्यं किमपि न जातम् अरे एतावता इदं सर्वं ब्रह्मणः कार्यं कृतं न भवतां मिथ्याज्ञानमनूद्य इदं ब्रह्मणो कार्यरूपम् इत्युक्तं वस्तुतो कार्यं नैव जातं ब्रह्म कारणमपि न अतएव कार्यात्मा कारणात्मा इति द्वौपि मिथ्याज्ञानकल्पितौ आत्मानम् अतः श्रुतिः कथयति अपूर्वं ब्रह्म ब्रह्मणे पूर्वम् इदानीम् अस्य पूर्वं रूपम् अयः अतः अयः कारणम् अपूर्वं नाम तस्य कारणं नास्ति इत्यर्थः अनपरं तस्मादन्यत् किमपि न जातम् एवम् अपूर्वम् अनपरमिति उक्तेः कार्यकारणता आत्मनः कुतः प्रमाणात् सम्भाव्य कार्यकारणघस्मरे घस्मरं नाम भक्षितं घस्मरः तद्मकः भक्षकः इत्यर्थः कार्यं च कारणं च आत्मना भक्षितं चेत् कुत्र भवति भक्षितं नाम आत्मरूपेण दृष्टम् इत्यर्थः यदा एतत् मूलरूपेण दृष्टं चषकं भक्षितं केन मूलरूपेण कार्पासेन वस्त्रं भक्षितं भक्षितमित्युक्ते तद्रूपेण विवेकेन दृष्टम् इत्यर्थः अंगुलीयकं सुवर्णेन भक्षितं भक्षितशब्दस्तु आलङ्कारिकः प्रयोगः वे भवतः बोधनः तथा कार्यकारणघस्मरे अतः एवं वार्तेकाराः कार्यकारणविषये व्याख्यास्यन् नैतस्मात् जायते किञ्चित् एतस्मादात्मनो न किञ्चित् जायते नायं जातः कुतश्चन अयमपि आत्मा कुतश्चन न जातः आत्मेत्येवं श्रुतिर्वक्ति कारणादि निषेधकृत् एवं आत्मा वर्तते स कारणमपि न कार्यमपि न इति निषेधं कृत्वा उच्यते तत्र प्रमाणवचनानि उदाहरणं गीतासु ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिमत् परं ब्रह्म न सत्तं नासदुच्यते इदानीं सदपि न असदपि न इदं तृतीयमिति अस्माकं मनसि किं भवति तथा वस्तु न भवति सत् चेत् अस्ति नास्ति चेत् असत् यदि सत् स्यात् यदि असत् स्यात् तृतीया कोटिः न भवति इति अस्माकं तर्कः अनुभवस्तु वर्तते तृतीया कोटिः वर्तते तत्र दर्शयिष्यामि तृतीया कोटिः कथम् इदानीं जनैः सति बुद्धिः प्रमाणदृष्टेषु वस्तुषु अस्ति अतः यद्यद् गम्यते दृष्टं वस्तु सत् अदृष्टं चेत् असत् एवमस्ति इदानीम् अहमत्र स्थितः
इंद्रियेभ्यो एको राशि इंद्रिय दृष्टस्य सर्वस्यापि सदिति वदामि तत्र अन्यत् नैव दृश्यते तदासम् अहं तस्मिन् पक्षे अस्मि इति प्रश्नः इति ज्ञानमस्ति ज्ञानं ज्ञेयविभागद्वयं करोति कथं विभागद्वयं न्याये ज्ञानेन दृष्टं सर्वमपि सत् अदृष्टं चेत् असत् तथैव किल लोके मम इदम् अस्ति ज्ञायते इदं सत् इदम् अत्र किमपि नास्ति अतः न ज्ञायते असत् द्वावेव राशिः सद्राशिः असद्राशिः ज्ञानेन गम्यते नाम अनुभूयते इदानीं प्रश्नः ज्ञानं कस्मिन् राशौ प्रविशति सद्राशौ प्रविशति चेत् एतत् द्रष्टुं न शक्यते अत्र प्रविशति एतत् द्रष्टुं न शक्यते उभयतो पृथक्त्वेन सदपि न असदपि न एवं साक्षी सुषुप्तौ प्रपञ्चो नास्ति इति कथयति जागृति अयं प्रपञ्चो वर्तते इति अनुभवेन कथयति इदानीं साक्षी तावत् उभयोरपि द्रष्टा जागृत सुषुप्त्योः तदानीं साक्षी अस्ति इति सदिति वदामः वा असदिति वदामः वा किं वदामः तदेव न सत्यं नासदुच्यते ज्ञेयं यत्तत् प्रवक्ष्यामि इदानीं किमुच्यते सद्राशिगतमपि ज्ञेयं नास्ति तत्र ज्ञातव्यं किं नास्ति कल्पितत्वम् असद्राशिरपि असत्पदार्थकस्य ज्ञेयत्वं वर्तते किन्तु ज्ञेयं यत्तत् प्रवक्ष्यामि यत् ज्ञात्वा अमृतमश्नुते यत् ज्ञानेन यस्य साक्षिणो ज्ञानेन अमृतत्वं यैव अश्नुते अमरणस्वरूपम् अहमस्मि साक्षी अमृतः अहमपि साक्षी अतः अहमपि अमृतः यज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्यं नासदुच्यते अनुभवस्य साक्षात् निर्देशः इदम् आगमोपदेशः इति वदामः आगमोपदेशः वयम् अस्माकं स्वानुभवेन परीक्षामः तस्य वाक्यम् अनुभव आरूढमेव अनुभव अनारूढं न इति गम्यते लोके तावत् तर्कमात्रेण किं वदामः द्विविधो हि पदार्थः सत्य असत्य तृतीयं नास्ति यदि लोके प्रमाणेन दृष्टं सत् प्रमाणेन अदृष्टम् असत् द्वावेव राशि तृतीयः पदार्थो नास्ति इति तर्कः तर्कस्य विरोधः अनुभवतर्कयोः विरोधे अनुभवस्यैव प्रामाण्यं न तु तर्कस्य अत्र इदम् उदाहरणं समीचीनम् अन्यमपि श्लोकम् उदाहरति यस्मात् क्षरमतीतोऽहं चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः क्षरं नाम व्याकृतं जगत् अक्षरं नाम अव्याकृतं जगत् यस्मात् क्षरमपि अतीतः अक्षरादपि च उत्तमः अक्षरादपि अतीतः च उत्तमो नाम पृथक्भूतः अतः लोके वेदे च अहं पुरुषोत्तमः उत्तमश्चासु पुरुषश्च पुरुषोत्तमः इति कथ्यते इत्युक्तवान् भगवान् एवं पञ्चदशे अध्याये उक्तवान् किल व्याकृतं जगत् अव्याकृतं जगत् तदुभयस्यापि अहं साक्षी स एष सम्प्रसारः अस्मात् शरीरात् समुत्थाय परञ्ज्योतिर्मसम्पद्य स्वेन रूपेण अभिनिष्पद्यते स उत्तमः पुरुषः इति श्रुतिः तत्र उदाहरणं वासुदेवेन यस्मात् क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः अग्रिमश्लोकः किं यो मामेवम् असम्मूढः तदपि दत्तं यो मामेवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन उत्तमश्लोकः एव यो मामेवम् असम्मूढः व्याकृति जगति निमग्नः मोहो नाम कल्पिते वस्तुनि प्रेम विविधं मूढः सम्यक् मूढः सम्मूढः कल्पिते वस्तुनि यदा यदा प्रेम भवति तदानीं मूढः भवति इदं किं तत् किं तत् ह्यः रात्रौ तत् कियानन्दः आसीत् तत्र गोष्ठ्याम् अब्बा
तत्र मम प्रकोष्ठेपि श्रूयते स्म सम्यक् उच्चैः ताडनं समीचीनं उत्साहेन वर्तेत तथैव बाल्ये अस्माभिरपि कृतम् इदानीं कर्तुं सामर्थ्यं नास्ति किं कुर्मः तत्र बाह्ये वस्तूनि अस्माकं यथा प्रेम यथा अभिमानः भवति तथा स्वरूपेण भवति अतएव आचार्यः कश्चन अपेक्षितः अस्माकं सर्वदा प्रेम बहिर्मुखं तत्र धामि यद्यपि कल्पितं वस्तु प्रेम्णः लेपनं कृत्वा प्रेम पेण्ट् कृत्वा अनन्तरं सम्यक् अस्ति किं सम्यक् अस्ति वा विवेकेन पश्यामः किमपि नास्ति किं करोति पेण्ट् करोति पेण्ट् नाम लिम्पति लेपनं करोति प्रेम लिप्त्वा अयो सुन्दरं कथमासीत् अद्भुतं बहु आनन्दम् इति सर्वेषु बाह्येषु वस्तुषु स्वस्वरूपे प्रेम अस्माकं शीघ्रम् उदाहरणं स्म एकं श्लोकं विशेषे एकः कुक्कुरः मार्गे अस्थि भक्षयति अस्थि जानाति अस्थि भक्षयति अस्थिः रक्तं न भवति तदपि एवमासीत् किञ्चित् शङ्कः भक्षयित्वा तत्र किम् अभवत् रक्तमागतं रुचिकरम् किं रुचिकरम् अस्थिन रक्तमागतं रक्तं कुतः आगतं स्वमुखेन कुक्कुरः अस्ति दष्ट्वा एवमेव विषयसुखमिति आत्मनः उद्भूतं सुखं विषये निधाय रुचिकरं चायं बहु रुचिकरम् इदं कुत्र रुचिकरस्य भवति रुचिस्तु आत्मनि अत एव वदति असम्मूढः बाह्यविषयेषु मोहवर्जितः मोहनाम उल्लेखेन प्रेम कल्पिते वस्तुनि प्रेम मोहः यः एवं बाह्ये वस्तुनि मोहं त्यजति स सर्वविद् भवति सर्वत्रापि आत्मानं पश्यति नित्यम् आनन्दम् अनुभवति भवतः क्षणिकः आनन्दः अपेक्षितो वा शाश्वतः आनन्दः अपेक्षितो वा नैरन्तर्येण प्रेम कर्तव्यं यद् सर्वमस्ति तत्र करोतु प्रेम केवलम् अनिच्छिन्य वस्तुनि विकारिणि तत्र प्रेम लिप्त्वा बहु सम्यक् बहु किं सम्यक् तृषा शिष्यत्यास्ये पिबति सलिलं शीतमधुरं शीतं मधुरं बहु सुखमिति पिबति कदा यदा तृषा भवति तदा इदं मधुरं तृषा भवति पिबतु इति तत्र करोति पिबति वा बुभुक्षा अस्ति चेत् खादति बहु रुचिकरं बुभुक्षा अपगते खादतु वमनं करोति न केवलं तावदेव उदरे पूर्णे महानसं गच्छति चेदपि वासना अय्यो कार्यं वासना अतः प्रतीकां व्याधेः सुखमिति विपर्यस्यति जनः मनुष्यस्य स्वरूपे सौन्दर्यमस्ति तत् सौन्दर्यं तत्र निधाय मध्ये कदाचित् प्राकृतिकं दुःखं भवति प्रकृतिवशात् तद् दुःखपरिहारेण तत्र सुखमिति भ्राम्यते दुःखपरिहारं करोति तदन्यदपि अस्ति तत्र नाम कथयामि एवं यो मामेवम् असम्मूढः जानाति पुरुषोत्तमम् उत्तमं पुरुषं मां सर्वस्य आत्मभूतं सर्वसाक्षिणं मां यथा आत्मा अहमस्मि सर्वसाक्षी सर्वात्मा इति जानाति स सर्वविद् सर्वं यथार्थेन वेत्ति एतदपि ईषत् खण्डशः जानन्ति किन्तु अन्यथा जानन्ति यत्किञ्चित् जानाति परमात्मानमेव जानाति ये वदन्ति परमात्मा सर्वेषु रूपेषु अनुप्रविष्टः तत्रापि सर्वत्रापि चैतन्यरूपेण सद्रूपेण प्रेमरूपेण सर्वत्र वर्तते किन्तु भवता किं क्रियते परिच्छिद्य रूपान्तरं कृत्वा तस्मिन् रूपे किञ्चित् प्रेम दत्त्वा बहु सुन्दरं बहु शोभनं समीचीनं पक्षे स एव मोहः अतः असम्मूढः मध्येषु मां सर्वभावेन भाति सर्वभावेन यत्र कुत्रापि गच्छतु स एव आनन्दः तदेव सुखं परमं सुखं शान्तं तेषां सुखं
शाश्वतं नेतरेषां तेषां शान्तिः शाश्वती नेतरेषां नित्यो नित्यानां चेतनश्चेतनानाम् एको बहूनां यो विदधाति कामान् तमात्मस्थं येन पश्यन्ति धीराः तेषां सुखं तेषां शान्तिः शाश्वती नेतरेषाम्। तत्र युक्तिः नैव दर्शिता, केवलम् अनुभवः तदेव आगमः इति चेत् युक्ति मुण्डके तावत् कुत्रापि विशेषतो युक्तिर्नास्ति, एवमेव अस्ति तथा अनुभवाय दृष्टश्चेत् पर्याप्तं। यत्र अनुभवो न जायते ज्ञानं न जायते तदानीं युक्तिः अपेक्षते। अत्रापि विदितं नाम व्याकृतम् अविदितं नाम अव्याकृतं विदिताविदिताभ्यां मन्यते क्षराक्षराभ्यां मन्यते एवं वेदेषु सर्वत्र एकरीत्या एव उपदेशः। तत्र किं भवति कार्यात्मानं दृष्ट्वा आधारभूतं किमपि कारणं भवेत् इति विचिन्त्य प्रथममिदं जगत् दृश्यते ये कार्यात्मा कार्यरूपेण अभाति तत्र आस्पदं स्यात् स एव कार्यात्मा केवलं कार्यं कार्यात्मना आस्पदेन सहितः कार्यात्मा। इदानीम् आस्पदं कार्यं नैव दृश्यते तदानीं विद्यते इति स एव कारणात्मा। कारणात्मो नाम अज्ञातः आत्मा कार्यात्मा नाम मिथ्याज्ञातः आत्मा। एक एव आत्मा अज्ञातमिथ्याज्ञातरूपेण कल्प्यते। एकावस्थायामेव भवति अवस्थात्रयेण यथा विवेकेन अतएव जागृत्यपि अवस्थात्रयं शक्यं द्रष्टुम्। इदानीं सर्वं मनसः चित्तमिति जागृत्यपि चिन्तयति तदानीं जागरणं तस्य स्वप्नः स्वप्नो भवति। इदं सर्वं यद् दृश्यते बौद्धमतेन जागृतिः स्वप्नप्रायः सर्वं मनोमयत्वात् मनः वासनारूपत्वात्। एवम् एकस्यामपि अवस्थायां तिस्रा अवस्थाः शक्यन्ते कल्पयितुं। किन्तु विवेकेन वदामः चेत् कार्यात्मा कारणात्मा व्याकृतम् अव्याकृतं व्याकृतेन सह वर्तते व्याकृतमपि अव्याकृतेन सह वर्तते। वस्तुतो उभयमपि आत्मनः न विद्यते। इदानीमपि कारणं कार्यं विद्यते कार्ये नष्टेपि कार्यं विद्यते न बीजरूपेण कारणमपि विद्यते। कदापि कार्यं कारणमिति उभयमपि नास्ति एक एव तद् उदाहरणः क्रमः उपदेशे क्रमः अत्र उच्यते। समीचीनम् अनुभव तर्हि यथार्थानुभवः प्रमाणम् अयथार्थानुभवः प्रमाणं। तत्र अनुभवयोः विरोधो नाम भिन्नप्रमाणानुभवयोः विरोधः न भवति। रूपग्रहणमस्ति शब्दग्रहणमस्ति शब्दग्रहणमपि अनुभवः रूपग्रहणमपि अनुभवः विरोधः न भवति। सत्यं सत्यम् अनुभवो नाम वदामि अहं भवता दृष्टं समीचीनं। द्वैतानुभवः एवं उच्यते। द्वैतानुभवस्य जीवः मनः कारणानि अनन्तरं द्वैतानुभवः। यदि करणे दोषो भवति यदि मनसि दोषो भवति मम अत्र
रक्तवर्णं वा हरितवर्णं वा ग्लास् धरामि, सर्वं रक्तवर्णं दृश्यते, हरितवर्णं दृश्यते। ओ एतत् किं ओ तथा हरितवर्णमस्ति वा अथवा नास्ति वा इति पृष्टे किं वदति भवान्? करणदोषेण यो अनुभवः स दुष्टोऽनुभवः। अत्र तावत् अद्वैतानुभवे साक्षी एक एव, करणानि न भवन्ति। यथा सुषुप्तौ अद्वैतानुभवो वर्तते वेदान्तपक्षे, इदानीं तत्पक्षे मास्तु। यत्र करणापेक्षा अस्ति तत्र दोषो भवति, यत्र करणापेक्षा न भवति तत्र अनुभवस्य दोषो नास्ति। अनुभवस्य द्विधा अर्थः। अनुभवो नाम साक्षी निश्चयः इत्यर्थः वर्तते। बुद्धौ निश्चयोपि अनुभवः। निश्चयार्थं पूर्वं दर्शनं भवति, एवं साक्षात् तदपि अनुभवः। इदानीं सुषुप्तौ अनुभवो विद्यते, सुषुप्तिविषयकनिश्चयः समीचीनः नास्ति। सुषुप्तौ अनुभवः कथं वर्तते उच्यताम् इत्युक्ते बुद्धौ यथा अनुभवो तथा निश्चयो वर्तते वा? सुषुप्तौ एवं नास्ति। एवं कथमस्ति न सुषुप्ति इति पृष्टे एवं नास्ति। कथमुत्तरं? चषकं कथं वर्तते? चषकं पङ्खः नास्ति इत्युच्यमाने चषकस्य अनुभवः उक्तो वा? सुषुप्त्यनुभवः कीदृशः? बुद्धिः पृच्छ्यतां। बुद्धिः किं कथयति? सुषुप्तानुभवविषये कल्पयति, यथा अनुभवः तथा न कथयति। किमपि अन्धकारैव किमपि न जानामि, सुषुप्तौ न जानामि इत्यस्य वाक्यस्य अर्थः भिन्नः, जागृति न जानामि इत्यस्य वाक्यस्य अर्थः भिन्नः। अथवा न जानामि इति पदम् जागृति सुषुप्त है। तत्र भेदः कः? जागृति न जानामि, इदानीं मम पाठः भवति, अहं न जानामि पाठार्थं, तत्र बुद्धिर्वर्तते, प्रयत्नोपि वर्तते, ज्ञानं नोत्पन्नं, बुद्धौ निश्चयः उत्पन्नः इत्यर्थः। जागृति न जानामि इत्यस्य प्रसङ्गः वर्तते, तत्र बुद्धिरेव नास्ति। कुत्र? सुषुप्तौ बुद्धिरेव नास्ति, न जानामि इत्यस्य कोऽर्थः? न जानामि जानामि उभयमपि नास्ति। तत्र जानामि न जानामि उभयमपि विद्यते। कुत्र? जागृति। सुषुप्ते तावत् जानामि न जानामि इति उभयमपि नास्ति। तथापि लोको वदति सुषुप्तौ न किञ्चित् जानामि तां किञ्चित्। अत एव वाक्यकारः वदति न सुषुप्तिकविज्ञानं नाज्ञासिषम्। नाज्ञासिषमिति सुषुप्तिकविज्ञानं न, सुषुप्तौ तथा अनुभवो नास्ति। कथं वदन्ति अनुभवं गृहीत्वा? तत्र इदानीं वार्तिकाराः कथयन्ति, शृण्वन्तु। वार्तिकाराणां श्रीकृष्णविषये कीदृशं गौरवमासीत् ते वदन्ति। इति वेदात्मनः साक्षात् वचनं श्रुतिसम्मतं। सः साक्षात् वेदात्मा श्रीकृष्णः कीदृशः? स्वयं वेदस्वरूप एव। अत एव पुरा प्रोक्ता मया नघ इत्यत्र पुरा वेदात्मना मया प्रोक्ता इति भाष्यकारः कृतः। कुत्र? इमं विवस्वते एवं न पुरा प्रोक्ता मया नघ। द्वितीय पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन आरम्भः नैव लभ्यते। झटिति कथयतु भवान्। विविधानां वैनिष्ठवः द्वे प्रोक्ता पुरामया पृच्छते। विविधा निष्ठा लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ।
तत्र पुरा इति शब्दस्य भाष्यकारः कथयति वेदात्मनाम अत एव इमं विवस्वते इत्यत्र कथं भवान् विवस्वते उक्तवान् वेदात्मना मया तदा कृष्णरूपेण इति न कृष्णस्तु अवताररूपेण वर्तते वेदरूपेण हिरण्यगर्भरूपेण विवस्वते इमं योगम् आत्मज्ञानं उक्तवान् इमं विवस्वते योगं प्रोक्तवान् अहमेयम् इत्यत्र पुनः अर्जुनः पृच्छति कथं भो अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् जानीयाम् मम पितामहस्य विवाहे अहं परिवेषणं कृतवान् इदानीं चिन्तयामि पितामहस्य पितुः विना पितुर्विवाहे भवति पितामहस्य विवाहे अहं सर्वेषां ब्राह्मणानां वा सर्वेषां परिवेषणम् इदं वाक्यं व्यक्तिगतं अतः कथम् उक्तवान् पृच्छति अर्जुनस्य प्रश्नः समीचीनः किन्तु भगवान् कथयति तथा नास्ति मम जन्मानि केवलम् अजोऽपि सन् नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवामि सम्यक् उक्तवान् अनुभवेनैव वस्तुतः यदि वयं स्वरूपे तिष्ठामः यानि कृष्णवाक्यानि अहमानि उक्तं तत्रापि अहममया शक्यते मत्तः परतरं किञ्चित् नान्यदस्ति धनञ्जय अहं यदि साक्षी स्याम् मयि सर्वाणि भूतानि स्थितानि मयि सर्वाणि अस्ति किल एवम् अहम् अहं शब्देन यद्यदुक्तं यदि साक्षिस्वरूपे तादात्म्यं गतः ज्ञानी तेनापि तथैव उच्यते अतः इति वेदात्मनः साक्षात् वचनं श्रुतिसम्मतम् अत्र जानामि न जानामि इति उभयथापि शक्यते तत्र जानामि न जानामि जानामि इति पक्षः एव नास्ति तत्रापि एवमेव अर्थः अत्र यथा जानामि तथा नास्ति तत्र इति तावदेव अर्थः तत्र जानामि न जानामि इत्यर्थो न सुषुप्तौ न जानामि इति आसीत् तत्तु इदानीं मिथ्याज्ञातदृष्ट्या मिथ्याज्ञातस्य यथार्थज्ञानं नास्ति चेत् मिथ्याज्ञानम् उच्यते किल अज्ञानेन किल मिथ्याज्ञानं भवति इति तस्य अग्रहणमस्ति उच्यते सुषुप्तिविषयकं सुषुप्तिविषये आत्मने यथार्थज्ञानं न भवति अज्ञानेन सह किल सुषुप्तिं गतः तत्र किं भवति एकं वाक्यं वदामि भाष्यकारः उक्तवान् मिथ्याज्ञान प्रतिबद्धो मिथ्यादि संबंधः सुषुप्त समाध्यादौ एवमस्ति भाष्यं मिथ्याज्ञान प्रतिबद्धः मिथ्याज्ञान पुरस्सरः किं भवति भाष्यं तत्रैव ते वदन्ति पश्यतु बुद्ध्यादिसम्बन्धौ सुषुप्तौ वर्तते इत्युक्तं समीचीनं मिथ्याज्ञानेन कल्पिता बुद्धिः सत्यसम्बन्धः बीजरूपेण तत्र वर्तते इदानीं बुद्धिर्वर्तते चेत् बुद्ध्या सह सर्वाण्यपि वर्तन्ते इति वक्तव्यं किल यदि बुद्धिः सर्वथा आत्मनि लीना सुषुप्तौ पुनः कथमुत्तिष्ठे एवं मिथ्याज्ञानप्रतिबद्धपदेन पदं न पश्यन्ति ते किं वदन्ति पश्यतु मिथ्याज्ञानपरस्परोऽयं सम्बन्धः सुषुप्तौ वर्तते इत्युक्ते मिथ्याज्ञानमपि वर्तते इति ते वदन्ति ते तैस्तथा उक्तम् इदानीं मिथ्याज्ञानेन यः कल्पितः मिथ्यादिसम्बन्धः स यावन् मिथ्याज्ञानं वर्तते केवलम् अवस्थान्तरगतेन न नश्यति
भागशक्तिर्मास्ति अत एव उक्तम् अव्याकृतप्रक्रिया सर्वथा दुष्टा इति न भवद्भिः किं क्रियते अव्याकृतमेव विद्या इति कृत्वा तेन अध्यासः उत्पन्नः इति कार्यकारणभावः न अपेक्षितः विद्याज्ञानम् आश्रित्य कथः सुषुप्तदृष्ट्या स्वरूपं तत् कथं भवति सति सम्पद्येन विदुः सति सम्पद्यामहे बहूनां किं भवति सुषुप्तौ पूर्णतया जीवः एकात्मतां गच्छति मोक्षो भवति इति भ्रान्तिः तस्य उत्तरं किम् सुषुप्तौ जीवः पूर्णतया परमात्मने एकतां गच्छति तर्हि मोक्षः स्यात् इति तेषाम् आक्षेपः उत्तरं किम् अधुनापि ब्रह्मैव अस्मि किन्तु न जानामि तत्र ब्रह्मस्वरूपेण एकत्वं मोक्षः नमो ब्रह्मस्वरूपेण सर्वदा एकत्वं वर्तते तद् ज्ञानमपेक्षितं तत्र ज्ञानं न भवति अतः सुषुप्तिमात्रेण मोक्षो न भवति इदानीमपि ब्रह्मणा एकत्वमस्त्येव सर्वस्यापि ज्ञानं कीदृशं वृत्तिरूपं नेष्टम् इत्युक्ते यथा अध्यासरूपः वृत्तिरूपः इति कल्प्यते तथा ज्ञानमस्ति भवता अग्रे गतं भवद्वाच्यं किञ्चित् ज्ञानं किं स्वरूपं वृत्तिरूपं वा तत् एकया दृष्ट्या वृत्तिस्वरूपम् एकया दृष्ट्या आत्मैव आत्मैव इत्युच्यते तदा तु सुषुप्तमपि आत्मा वर्तते इदानीं मुक्तैव विमुक्तश्च विमुच्यते सुषुप्तो विमुच्यते इति कुतः भो यदि आत्मरूपेण वर्तनमेव मुक्तिः इति भवता उच्येत कदा आत्मरूपेण न वर्तते जीवः अध्यात्मदृष्ट्या यथा अध्यासः वृत्तिरूपः इति मिथ्या प्रत्ययरूपः इत्यस्य प्रत्ययरूपस्तु कालादुत्पन्नप्रत्ययस्तादृशः न आकाररूपप्रत्ययः न अहमस्मि इति प्रत्ययः अहमस्मि इति प्रत्ययस्तु कालं नोत्पद्यते काले नोत्पद्यते कदाचित् अतएव अनादिर्ग्रन्थः इत्युक्तं कालादौ यदि उत्पद्यते प्रत्ययः अयं अध्यासः कदा अभवत् इत्यादि प्रश्नाः भवेत् मिथ्याप्रत्ययरूपः तामसो हि प्रत्ययः विद्यात्मकः सर्वत्र अब्रह्मप्रत्ययः विद्यामात्रः प्रत्ययशब्देनैव भाष्ये करिष्यते वस्तुवाचकशब्दः कुत्रापि नास्ति कल्पितम् अत्र मम वार्तिकाराणां श्रीकृष्णे कीदृशं गौरवम् आसीत् इत्यत्र कानिचन उदाहरणानि वक्ष्यामि इति वेदात्मनः साक्षात् वचनं श्रुतिसम्मितं सर्वान्तर्यामिणः शौरेः इदानीमपि स एव अस्माकम् अन्तर्यामी बुद्धौ नियम्य सर्वान् नियमयति भगवान् एकं वाक्यम् उक्तवान् मम तु सर्वेषां बुद्धिः मम हस्ते अस्ति इतरत् सर्वं तेषां हस्ते प्रपञ्चे भवतः यदि स्मरणं स्यात् अन्तर्यामिणः सन्निधानेव मत्तस्मृतिज्ञानम् अपोहरञ्च सर्वस्य चाहम् अधिसन्निविष्टः मत्तस्मृतिज्ञानम् अपोहरञ्च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकं वेदविदेव बुद्धि इतरत् सर्वप्रपञ्चः अत्र अयम् अर्थः अहं सम्पादयामि
इदं मम अस्ति इदं प्राप्तमिति बुद्धौ वयं चिन्तयामः सम्पादितमित्येव चिन्त्यता बहुधा सम्पादितं बहूनि भवनानि बहूनि कार्यानानि बहूनि वस्तूनि कोटिशः धनानि यदि बुद्धौ ज्ञानं नष्टं स्मरणं नष्टं तदानीं किं भवति सम्पादितं वा एकः वैद्यपत्नी वर्तते नळिनी इति नाम थैराइड् आसीत् थैराइड् सा मात्रां गृहीतवती किमभवत् तस्याः सर्वत्र विस्मरणं किमपि मम भोजनं भुक्त्वा भोजनं दीयते भोजनग्रहं कृत्वा शौचग्रहणं करोति किं भवति भोजनग्रहं कृत्वा शौचग्रहणम् इत्युक्ते कार्यं किं भवति पश्यतु मनुष्यस्य इति स्मृतिः नष्टा बुद्धिर्नष्टा चेत् सर्वं नष्टं वयं वदामः मम बुद्ध्याहं सर्वं सम्पादिष्यामि बुद्धिरेव मम हस्ते न चैतन्यगृहीता बुद्धिः मत्तस्मृतिः यदि स्मरणं स्यात् तर्हि बुद्धौ चैतन्यस्य रूपेण मम कदाचित् असक्तं चिन्तयामि ज्ञानेन न स्मरामि कदाचित् स्मरणं भवति स्मरणाभावे किं करिष्यामः किमपि कर्तुं न शक्यते महाभारते कर्मः चिन्तयति स्म इन्द्रदत्ता शक्तिरस्ति श्वः युद्धे अहं प्रयोक्ष्यामि अर्जुनदासनः अर्जुनः म्रियते अर्जुनं म्रियते पाण्डवाः हताः भवन्ति प्रतिदिनं रात्रौ चिन्तयति प्रातरारभ्य पुनः रात्रपर्यन्तं शक्तिरस्ति स्मरणं न भवति भगवान् एव कथयति रात्रौ चिन्तयति स्म अहं प्रातः विस्मरणं करिष्यामि पुनः रात्रौ श्वः एवमेव जीवः आरभ्य अहं सम्यक् दृढनिश्चयः जपं करिष्यामि साधनं प्रातः विस्मरति रात्रौ स्मरति प्रातः एतेन अस्माकं सर्वं कस्य हस्ते चैतन्यस्य साक्षिणः हस्ते तदेव सर्वान्तर्यामिणशौरेः सर्वान्तर्यामी परमात्मा सर्वान् अन्तः स्थित्वा तेषां शरीरेण तान् अन्तर्यमयति तस्य पृथक् शरीरं नास्ति अस्माकं शरीरम् अस्माकम् इन्द्रियाणि अस्माकं बुद्धिः तेनैव तद् नियमयति यथा विद्यते तत्र उपाधिनैव तद् भ्रमयति तस्य पृथक् आकाशे एवं स्वरूपमस्ति वा एवं चैतन्यस्यापि शरीरान्तर्गतं तत्सर्वं तेनैव नियम्यते अन्तः नियमयति इति अन्तर्यामी ब्राह्मणे अस्ति अन्तर्यामी ब्राह्मणः श्रुतं वा बृहदारण्यकोशम्यकस्ति एतस्य वाक्यस्य प्रशासने राज्ञी सूर्याचन्द्रमसौ तिष्ठता इत्यादि तत्र अन्तर्यामी ब्राह्मणम् एकमस्ति सर्वान्तर्यामिणशौरेः नोपेक्ष्यं तद्भवादृशः ईदृशं वचनमस्ति भवतामेव उपेक्षा करणीया इत्युक्त्वा तत्रैवं सति यो मूढः कार्यकारणदर्शनः पश्यतु वाक्यं यः मूढः नाम मोहं गतः मोहः वैचित्ये इति धातुः मूढः कार्यं पश्यति कार्यं पश्यति कारणमानयति कार्यं कारणं किमपि कृत्वा किमपि नोत्पद्यते यः कार्यकारणदर्शनः सर्वदा कार्यं कारणमिति अन्विष्यते क्रियायामेव निमग्नो भवति तस्य मोहः अधिकः सः मूढः क्रिया किमर्थं क्रियते कारणेन कार्यम् उत्पादयति नैव किञ्चित् उत्पद्यते न किञ्चित् कारणमस्ति कार्यकारणभावेन यः जगत् पश्यति सः अत्यन्तं मूढः एतेन तार्किकाणां मतं गतम् अस्मिन् प्रपञ्चे कार्यं वा कारणं वा किमपि नास्ति एतेन किं भवति कार्यकारणदर्शी पराङ्मुखं बहिर्मुखो भवति यो हि बहिर्मुखः प्रवर्तते इष्टं मे भुजा अनिष्टं मा भूमिति न तत्र आत्यन्तिकं पुरुषार्थं लभते समन्वयसूत्रे भाष्यम् अतः सर्वस्यापि इष्टं मे स्यात् अनिष्टं मा भूत् किन्तु भवतः मार्गः दुष्टः इच्छा समीचीना इच्छा का अनिष्टं मा भूत् इष्टं मे स्यात्
इष्टं कुत्र भवति अन्तर्दर्शनेन भवति सर्वमिष्टं लभ्यते सर्वत्रापि तदेव सौन्दर्यम् अतः परामुखं निरध्यात्तम् आत्माकृत्स्नत्वदर्शनम् आत्मनि अकृत्स्नत्वदर्शनं भेददर्शनम् एक एव आत्मा स्वयमेव सर्वं भित्त्वा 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 छित्त्वा छित्त्वा तत्र उत्तमम् अधमम् उत्तमम् अधमम् ईचा ईचा महान् अल्पा एवम् एवं कल्पयति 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 अनर्थं रागः रागः नाम समूहः एवं दर्शनं ब्रह्म इति इदानीं करोति एवं भवान् भेदबुद्ध्या पश्यति तदानीं किं भवति एवं पश्यति किल अन्यं भवान् इति निर्दिशति सः चिन्तयति अहं तस्य आत्मस्वरूपमेव तथापि माम् अन्यमिव पश्यति इति भवतो मनः आकर्षति मोहेन यो यो भेदबुद्ध्या पश्यति परमात्मानं तत्तद्रूपं तस्य मनसि मोहं निधाय वैराकृष्टं भवति तिरस्करोति अहं परमात्मा एव अस्मि माम् एवं भेदबुद्ध्या पश्यति वा त्वं छी इति कृत्वा तिरस्करोति तस्य मनसि एवं करोति किं करोति मोहमुत्पादयति यस्य यस्य भेदबुद्धिर्भवति तस्य मोहो जायते अत्र भारतीयकालः सम्यक् कथयति पश्यतु ब्रह्मेति जातिनिर्देशः अत्र मन्त्रे ब्रह्मतं पराराज्योऽन्यत्र आत्मनो ब्रह्मवेद क्षत्रं तं पराराज् इत्यस्ति अग्रे क्षत्रशब्दो वर्तते अत्र पूर्वं ब्रह्मशब्दः वर्तते अतः अस्य ब्रह्मशब्दस्य अर्थः ब्राह्मणजातिः इत्यर्थः ब्रह्मेति जातिनिर्देशः क्षत्रसन्निधिकारणात् सान्निध्येन अग्रिमपदं दृष्ट्वा पूर्वपदस्य अर्थः अमरकोशे तथैव इदानीं विघ्नोऽन्तराय प्रत्यूहः इति पदत्रयमस्ति अमरे तावत् समानार्थकपदानां निर्देशः अमरकोशे विघ्नः इति अर्थं जानीमः अन्तराय प्रत्यूहः इत्युक्ते पार्श्वे अस्ति पश्यतु अतेन अयम् अर्थः एवं कुत्रचित् साहचर्या च कुत्रचित् इत्येव उक्तम् अत्रापि क्षत्रसन्निधिकारणं कारणात् ब्रह्मेति जातिनिर्देशः ब्रह्मजातिः परादध्या असम्यक् दर्शिनं नरं ब्रह्मजातिः इति दृश्येत स जातिः एनं तिरस्कुर्यात् इदानीम् अस्माकं व्यवस्थायां व्यवहारे वर्णाश्रमव्यवस्था नष्टा कौटुम्बिकी अपि व्यवस्था नष्टा वर्णाश्रमव्यवस्था प्रायेण नष्टा प्रायः कुत्रापि नास्ति चातुर्वर्ण्यं चतुराश्रमः ब्रह्मचारी व्यवस्था केवलं वदामः यावत् विवाहो न भवति तावत्पर्यन्तं स ब्रह्मचारी कदाचित् 65 वर्षाणि विवाहो भवति कन्या नैव दीयते कदाचित् इदानीं ब्रह्मचारी तस्माकं ग्रामे कश्चन 70-वर्षीयः विवाहः अभवत् स मृतः सः ब्रह्मचारी वा न वा भूमिनो विवाहः अभवत् अतः ब्रह्मचारी पृष्ठं किं ब्रह्मचर्यमस्ति तत्र किमपि गन्तुं कन्या न परिणीयते चेत् कन्या नैव इच्छति कुत्र लभ्यते कन्या अवश्यं ब्रह्मचारिणः स्थायित्वेन अन्यमार्गं नास्ति अलाभात् कन्यायाः लोके इदानीं तादृशी व्यवस्था विशेषतः ग्रामे विद्यमानानां तरुणानाम् ईदृशी स्थितिः न कापि इच्छति चेत् ग्रामे विद्यते वा अत्रापि सैव अवस्था जननीया भ्रान्तिः सर्वत्र देशे ते किमिच्छन्ति स्वयं कार्यं कृत्वा धनं प्राप्य स्वतन्त्रा भवामि अनन्तरं प्रणेष्यामि स्वतन्त्रा भवति चेत् को अहं प्रणेष्यामि स्वतन्त्रा एव तथैव अस्तु प्रसङ्गादुत्तमः एवं यदस्ति तन्न जानाति यन्नेह अस्ति तदीक्षते वस्तुतः अग्रे यदस्ति तन्न जानाति यन्नास्ति तदीक्षते यदस्ति सद्रूपः किन्नास्ति प्रपञ्चः तद् ईक्षते प्रपञ्चो विद्यते यद्विद्यते तन्न पश्यति एवमस्ति इत्येवम् अपराधोत्थ कोपाविष्टा इव बालिशः जातिः कोपाविष्टा हे अहं यथा अस्मि तथा न पश्यति माम् अन्यथा पश्यति वा भवान् इति प्रत्येकं वस्तु भेददर्शिनं मोहमुत्पादयति इदं पश्यामि
इदं ब्रह्मेति पश्यति चेत् समीचीनम् इदं चषकं पश्यति वा अहं ब्रह्म अस्मि मां चषकरूपेण पश्यति सा जानाति तत्रापि चैतन्यं किल ओ भवान् चषकम् अचेतनं किं जानाति इति नैव चिन्त्यताम् इदं किं चैतन्यमेव चैतन्यस्य ज्ञानमस्ति यदा चैतन्यं केवलं चषकमिति जानाति अनुक्षणं तस्य कोपः तस्य अरे भवतः स्वरूपमस्मि भिन्नत्वेन पश्यति छी इति कृत्वा मोहज्ञानमे पाशमेव आगच्छति तत्र आगच्छति इदं समीचीनं अन्ततो गत्वा आलिङ्गनकाले पिशाचिः पूर्वं किं सुन्दरं यदा आलिङ्गते तदानीं सा पिशाचिः व्यासकथायां कथा वर्तते समीचीनं वैशम्पायनस्य शिष्यस्य एकं वाक्यम् उपदिष्टं मात्रा स्वस्रा दुहित्रा वा नैकशय्यासरो भवेत् बलवान् इन्द्रियग्रामो विद्वांसनं विकर्षति एवं श्लोकं लिखित्वा ते अनुष्ठानाय आध्यात्मिकं गतः व्यासः एष शिष्य वैशम्पायनः किमेवं मात्रा स्वस्रा दुहित्रा वा नैकशय्यासनो भवेत् बलवान् इन्द्रियग्रामो विद्वांसनं विकर्षति समीचीनं नास्ति विद्वांसं नापकर्षति इति परिवर्तितवान् गुरुणा लिखितं शिष्येण किं कृतं विद्वांसं न अपकर्षति तत्र ज्ञातं तैः स्नानं भवतां शिष्येण कृतम् अनन्तरम् एषः वस्त्रादिकं गुरुजाने नदीतीरकरः पश्यति तरुणी निमग्ना भवति तत्र उय्यो तरुणी निमग्ना भवति इति तां तरुणीं कृपया एव उद्धातुं गतवान् वस्त्रादिकम् अस्तव्यस्तमासीत् सा गृहीतवती कण्ठं तदानीं तस्य विवेको नष्टः सा उक्तवती मामितः उत्थातुं न शक्नोमि मां वः इति सा उत्थितवान् अश्वत्थक्षणासीत् प्रदक्षिणं कुरु मम प्रदक्षिणं कार्यम् आर्द्रवस्त्रेण मया शक्तिर्नास्ति इति सा उक्तवती सर्वं प्रदक्षिणं कुर्वन् आसीत् शिरसि कंठाडत् विद्वांसमपि कर्षति पश्यति व्यासः तरुणीना एकैकस्मिन् विद्वांसमपि कर्षति विद्वांसं नापकर्षति न एवं सर्वोऽयं पदार्थः अन्यथा दृष्टः अवश्यं मोहम् उत्पादयति आत्मरूपेण दृष्टस्य एकस्यैव मोहो नास्ति अय्यो बहु कष्टं भवति प्रपञ्चः सर्वथा ओ क्लेशाय अतः कैवल्यात्तां तं पराकुर्यात् कैवल्यमार्गे मोक्षमार्गे गन्तुं न मुञ्चति एषः प्रपञ्चः मोक्षमत्र तत्र किम् आवश्यकम् आन्दास्य कैवल्यात्तां पराकुर्यात् देवादिनो मुञ्चन्ति इत्यस्ति न चैतदृष्टं देवानां मर्त्यं परिवर्तनं कैवल्यात्तं पराकुर्यात् विप्रजातिः परामुखम् एवं परामुखं नाम आत्मा अंतर्मुखं नास्ति बहिर्मुखं कोऽपि कैवल्यमोक्षमार्गे गन्तुं नैव मुञ्चति अजादिब्रह्मतत्त्वं मां योऽयं जात्यात्मना ईक्षते अहं जन्मरहितं ब्रह्मैव अस्मि मयि जन्म कल्पयति वा तर्हि करोमि इति तद् तथा करोति सर्वं वस्तु जन्मरहितं ब्रह्मैव जन्मरहितं वस्तु एवं जन्मयुक्तम् इदमिदमिदं पश्यति तर्हि भवतः दुष्टा बुद्धिरस्ति इति गृहीत्वा बुद्धिं गृहीत्वा पाठयति मोहसागरे पाठयति एवं उक्त्वा इदानीम् एकं श्लोकं भवता श्रुतं स्यात् किं तेन न कृतं पापं चोरेण आत्मापहारेण योऽन्यथा सन्तमात्मानम् अन्यथा प्रतिपद्यते श्लोकश्रुतः तत्र किञ्चित् वक्तव्यमस्ति आत्मानम् अन्यथा प्रतिपद्यते
यः योऽन्यथा सन्तमात्राणम् अन्यथा अन्यथा सन्तम् इत्युक्ते सर्वात्मभूतं सन्तम् अन्यथा प्रतिपद्यते परिच्छिन्नरूपेण जानाति। अहं सर्वोऽस्मि किन्तु अहम् एतावदेव अवधानी अस्मि इति चिन्तयामि स चोरः। सः कः? चोरः। न केवलं चोरः, अनृतवादी उभयमपि कथमिति वदामः। किं तेन न कृतं पापं चोरेण आत्मापहारेण। चोरशब्दार्थः अस्माभिः ज्ञेयः। अस्माकं सूत्रकारेण यथा कथञ्चित् परस्वम् अभिमन्यते स चोरः इत्युक्तं। परस्वं नाम व्यवहारदृष्ट्या इदं मन्यते इति अस्ति। तं मदीयमिति चिन्तयामि चेत् चोरः, नयामीति न। मद्गृहे बहूनि वस्तूनि सन्ति, तद् परस्वम् अभिमन्यते, मदीयमिति चिन्तयति, अनुक्षणं सः कः? चोरः। चोरस्य मद्गृहे बहूनि वस्तूनि अन्यगृहस्य सन्ति, किन्तु अहं मदीयमिति न चिन्तयामि, तस्य गृहस्य एव इति अहं चिन्तयामि, तदानीम् अहं न चोरः। तद्गृहे एव अस्ति, तन्मदीयमिति चिन्तयामि, तदानीमपि अहं चोरः। एवं मदीयत्वाभिमाननिमित्तः चोरः। अत्र किं भवति? आत्मा सर्वोऽस्ति, तम् आकृष्य केवले देहे निहितवान्, तेन चोरेण आत्मापहारे। आत्मापहारे नाम आत्मानम् अन्यथा चिन्तितवान्, अत एव चोरेण किं भवति? आत्मापहारे। आत्मा अपहर्तुं न शक्यते, सर्वत्र व्याप्तोपि परिच्छिन्ने प्रदेशे एतावदेव इति अपकृष्टवान् किल, अत एव चोरत्वं। चोरः अत्र चोरो नाम मिथ्याज्ञानी इत्यर्थः। चोरः मिथ्याज्ञानी, यः यः मिथ्या जानाति सः चोरः। मिथ्याज्ञानी चेत् अनृतमपि वदति। इदं चषकमिति वदामि चेत् वस्तुतो अनृतं, तत्त्वं किं? ब्रह्मैव। सर्वमपि ब्रह्मैव सत् अनृतमपि वदति। मनुष्यस्य त्रयो दोषाः: चौर्यम्, अनृतं, व्यभिचारः इति। प्रथमं चौर्यं कृतम् आत्मापहारे, द्वितीयम् अनृतं वदति अध्यासी, अन्यथा अन्यथा करोति, तृतीयं तत्र प्रेम करोति, यत्र करणीयं तत्यक्त्वा अन्यत्र करोति, तेन व्यभिचारः। एतेन मिथ्याज्ञानिनः त्रयमपि सर्वदा क्रियते: चौर्यम्, अनृतं, व्यभिचारः। व्यभिचारो नाम पदार्थेषु प्रेम। परमात्मनि प्रेम कर्तव्यमासीत्, परमात्मानं सर्वात्मानं त्यक्त्वा तस्मिन् अन्यत्र, यथा पतिं त्यक्त्वा अन्यत्र प्रेम करोति सा व्यभिचारिणी इत्युच्यते। अस्माकं सर्वेषां पतिः परमात्मा, पतिर्नाम स्वरूपं, तत् त्यक्त्वा अन्यत्र बाह्यवस्तूनि प्रेम करोति, सर्वोऽयम् अध्यासी व्यभिचारी। एवम् अनृतवादी, व्यभिचारी, तथैव चोरश्च, त्रयमपि प्रत्यहं पापं वयं कुर्मः। अप्रयत्नेन कुर्मः, बुद्धिपूर्वकं न, मिथ्याज्ञानपूर्वकम् एतत् पापत्रयं प्रत्यहं कुर्मः। एकमस्ति श्लोकः: व्यापकता हतात् प्रदक्षिणेन व्यापकता, पदयात्रया व्यापकता हताते, ध्यानेन चेतः परता हताते, क्षमस्व नित्यं त्रिविधापराधं श्लोकः। पदयात्रया त्वां द्रष्टुं गच्छामि इति काशीं गच्छति, सर्वत्र स्थितं देहं काश्यां पश्यामि इति गच्छति, तेन सर्वगतत्वं परमात्मनः नष्टम्। अस्य बुद्धौ परमात्मनः नष्टं विना एषः सर्वगतः परमात्मा एकदेशस्थः इति। कुत्र अस्ति परमात्मा?
विश्वनाथमन्दिरे सर्वव्यापी सः सर्वदा वर्तते तथापि यात्रां करिष्यामि इत्युक्ते सर्वव्यापी न इत्येव किल त्वद्यात्रया व्यापकता ध्यानं करिष्यामि ध्यानेन चेतः परता मनोऽपि अतीतमिति तद् गतं मया अन्यदपि तद्यात्रा चेतः परतः जाते क्षमस्व नित्यं त्रिविधा पराधमिति चतुर्थं चरणं बहु सम्यक् अस्ति अतः तद्यात्रया व्यापकता जाते ध्यानेन चेतः परतः जाते अन्यदेकमस्ति अस्तु एवं यदा अस्माभिः आत्मस्वरूपम् अनभिज्ञाय सर्वत्र स्थितम् आत्मानम् नाभिजानाति अन्यथा पश्यति आत्मानमपि अन्यथा चिन्तयति अहम् एतावानेव अस्मि परिच्छिन्नोऽस्मि तदानीं चौर्यम् अनृतं व्यभिचारितं प्रायः न कृतम् अत एव किं तेन न कृतं पापमिदं किं पापं न कृतं वस्तुतः सर्वस्य अयं स्वाभाविको दोषः तथापि परिहार्यः यो न वेद आत्मयाथात्म्यं वेदजात्यादिमत्तया स यतो जातिस्थं परारध्यात् जडं नरं सः चैतन्यं जडरूपेण दृष्टः इदमिदमिदमिति दृश्यरूपेण यदि पश्यति मिथ्याज्ञानी दृश्यं किं भवति जडम् अचेतनं तर्हि वस्तुतो किं विद्यते चैतन्यं जडरूपेण पश्यति मां जडरूपेण पश्यति वा त्वं जडो नाम मूर्खः यः चैतन्यं जडरूपेण पश्यति सोऽपि जड एव जडो नाम मूर्खः अमरे किल जडः अज्ञः जडो अमरपुरुषः एवं जडं नरं मूर्खं नरं तिरस्करोति प्रपञ्चे एव तिरस्करोति परमात्मा किमपि शिक्षां न ददाति यः मिथ्यादर्शी मिथ्यादर्शनमेव तस्य क्लेशं आवहति अस्माकं कश्चन आरोपयति भवान् चोरः भवान् अनृतवान् तदानीं यः आरोपयति तस्य आरोपस्य फलं वा अस्माकं तस्य आरोपस्य फलं देयं वा प्रश्नः ज्ञातवः इदानीं परमात्मा सर्वत्र वर्तते तस्मिन् एते आरोपाः कृताः त्वं जडः त्वम् एवं विकारी एवम् आरोपः कृतः सर्वेपि अस्माकं बुद्धिदोषात् आरोपः कृतः इदानीं परमात्मनः सामर्थ्यमस्ति वा न वा शिक्षितुम् अस्ति तथापि तुष्टिं साधनं यः करोति जीवः सः मम आत्मा अनेन जीवेन आत्मना इति तथा जीवविषये स शिक्षा न भवति किन्तु तस्य मिथ्यादर्शनमस्ति मिथ्याज्ञानं तद् फलं प्रयच्छति अत एव लोके अस्माकं यदि आरोपयति अस्माकं दुःखं न स्यात् यः आरोपी सः दुःखम् अनुभवेत् माम् एवम् उक्तवान् माम् एवं चिन्तितवान् इति इदानीम् उभयोः सख्योर्मध्ये परस्परं कदाचित् आरोपो भवति भवान् इदानीं महाजनस्य पुत्रः मां नैव चिन्तयति न गणयति इत्यादि आरोपो भवति किल लोके व्यवहारे प्रसिद्धम् आरोपं करोति यः सः दोषी वा तस्य दुःखं वा यस्मिन् आरोपो भवति सः दुःखी वा यस्मिन् करोति सः दुःखी न भवति वा सः तस्य दुःखं न भवेत् तस्य दुःखं तस्य पापं माम् अन्यथा चिन्तयति व्यवहारे यः चिन्तयति तस्य दोषः मम किं यथा अहमस्मि सः न जानाति माम् अयं वृद्धः अयं मूर्खः अयं जड इत्यादि चिन्तयन्ति यथा अहमस्मि तथा न जानन्ति अज्ञानेन किल तस्य फलम् अज्ञानं प्रयच्छति मया देयं किमपि नास्ति मम व्यथा एव नास्ति एवं व्यवहारेण भवितव्यं किं करोति यो न वेद आत्मयाथात्म्यं वेदजात्यादिमत्तया
सयद्यतो जातिस्थं पराध्याज्जडं नरं सर्वदा अविविचार्येकं विभिचार्यार्थबुद्धिषु यत्तत्त्वं गम्यते प्रत्यक् तदेव अनात्मवस्तुनः अंतर्मीयबलाज्ञानं प्रत्यङ्मोहज संशयं बाधते अव्यभिचारित्वा व्यभिचारितमन्वयम्। इदानीम् एकः श्लोकः समाप्तम्। श्वः अद्य मध्याह्ने अस्ति वा न वा? 11:15 अस्ति। दिनत्रयं मम अवकाशः। अद्य श्वः भानुवासरे यदा कदाचित् एकस्मिन् दिने त्यक्तं किल भानुवासरे कुर्मः इति